శ్రీ వెంకటేశ్వర ప్రపత్తి. ఈశానాం జగతోస్య వెంకటపతేర్విష్ణోం పరాం ప్రేయసీం తద్దక్షసలని చ వాసరసికాం తక్షాంతి సంవర్ధినీం పద్మాలంకృతపాణిపల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాదిగుణోజ్వలాం భగవతీం వందే జగన్మాతరం. శ్రీమన్కృపాజలనిధే కృతసర్వలోక సర్వజ్ఞశక్తనతవత్సల సర్వశేషిన్ స్వామిన్ సుశీలసులభాశ్రితపారిజాత శ్రీవేంకటేశచరణం శరణం ప్రపద్యే. ఆనూపురార్చితసుజాతసుగन्धिपुष्प सौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवेने पिभासानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. सद्यो विकासि समुदित्वरसान्द्रराग सौरभ्यनिर्भरसरोरुहसाम्यवार्तां सम्यक्चुसाहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. रेखामयध्वजसुधाकलशातपत्र वज्राङ्कुशाम्बुरः कल्पकशङ्खचक्रैः भव्यैरलङ्कृततौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. ताम्रोदरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांसुभिरधस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपरिक्रममादधानौ कान्ताववास्मनसगोचरसौ कुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. लक्ष्मीमहीतधनुरूपनिजानुभाव नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. नित्यानमद्विधिशिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमःप्ररोहैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. विष्णोपदे परम इत्युदितप्रशंसौ यौमद्म उत्स इति भोग्यतयाप्युपात्तौ भूयः सधेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. पार्थाय तत्सदृशसारथिना त्वयैन यौदस्वितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. मन्मूर्ध्निकालीयफणिविकटाट्टवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. अम्लानहृष्यपदवीनतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ
आनन्दिताखिलमनोनयनौ अतैत्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातुः सनाविवशिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौति श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्धदृगञ्जलेन सौम्योपयमन्त्रिमुनिनाममदर्शितोति श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीसश्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्यां नित्याश्रिताय निरमज्जगुणाय तुभ्यं श्यां किङ्करोरुषगिरीश न जातु मह्यम्।